संस्कृत अभिमानिभ्यः ये वर्तन्ते तेभ्यः हृदयपूर्वक नमस्कारान् वितीर्य यत्किञ्चित् वक्तुमुत्सहे आदौ काप्रे महोदयेभ्यः अत्र गीता प्रवचनमालायाः आयोजकेभ्यः नरेन्द्र काप्रे महोदयेभ्यः मम कार्तज्ञपूर्वक नमस्कारान् निवेदयामि। अत्र काप्रे महोदयस्य प्रयत्नवशादेव मम गुरूणां प्रवचनं संस्कृतभाषायां मम गुरूणां गीता सर्वसंग्रह रूप प्रवचनं नाम गीतायाः मूल्याङ्कन प्रवचनं यदासीत् तादृशस्य प्रवचनस्य श्रवणभाग्यं मम सञ्जातमिति कृत्वा काप्रे महोदयेभ्यः अहम् आदौ नमस्कारान् समर्पयामि। अपि च ये प्रतिदिनं मङ्गलाचरणम् अकुर्वन् तेभ्यः अपि मम नमस्कारान् निवेदयामि। ते तत्तत् प्रवचनात् प्राक् गीतायाः गानं कृत्वा ते प्रवचनमालायाः सौन्दर्यम् आपादितवन्तः। तस्मात् तेभ्यः अपि मम नमस्कारान् समर्पयामि। अत्र गीता सुगीता कर्तव्या इति नाम्ना प्रायशः सर्वे पंडिताः प्रवचनमालायाम् अस्यां स्वकीय भाषणैः अस्मान् तोषितवन्तः। ते विशिष्य गीतायाः यानि भाष्याणि वर्तन्ते तानि भाष्याणि अधीत्य नाम पर्यालोच्य परिशील्य गीतायाः यत् सारं वर्तते तत् सारमुद्धृत्य अस्मान् ते अबोधयन्। अपि च अनेके विषयाः तैः पण्डितैः प्रस्तुताः वर्तन्ते। अत्र प्रवचने ये पण्डिताः भागम् अभिरुण्ठन् श्रवणेन अस्माकं संस्कृतभाषणविषये धैर्यं सञ्जातं। संस्कृतभाषया एव संलापः कर्तव्यः इति कश्चन अंशः अस्माभिः सम्पादितो वर्तते। अपि च कथं गीताश्लोकपठनं कर्तव्यमिति अयमपि विषयः अस्माभिः ज्ञातो वर्तते। अपि च तदा तदा व्याख्यानमध्ये ये अत्र मुख्यश्लोकाः वर्तन्ते अनादिमत् परं ब्रह्म इत्यादि स्थलेषु कथं पदच्छेदः कथं कर्तव्यः इत्यपि बोधः अपि अस्माभिः सम्पादितो वर्तते। तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः इति मुख्यतमः उपदेशः भगवता परमात्मना श्रीकृष्णेन कृतः वर्तते। अत्र अस्माभिः गुरुभिः एवम् उदीरितमासीत्। किमिति अत्र अस्माकं सिलबस् ग्रन्थः उपनिषदः सिलबस् ग्रन्थत्वेन उपनिषदः विराजन्ते। टेक्स्ट् बुक् रूपेण ब्रह्मसूत्रग्रन्थः विराजते। गैड् बुक् रूपेण भगवद्गीता विराजते। तस्मात् कारणात् भगवद्गीतायाः ज्ञानार्थम् उपनिषद्ज्ञानम् आवश्यकं, ब्रह्मसूत्रज्ञानम् आवश्यकं, प्रप्रथमतया संस्कृतभाषाज्ञानमपि अत्यावश्यकमिति तत्तत् प्रवचनश्रवणेन अस्माकं बोधः जातः। तस्मात् कारणात् अस्माभिः किं कर्तव्यं वर्तते, तद्विद्धि प्रणिपातेन केवलं मासात्मकप्रवचनश्रवणेन गीतायाः विषये ज्ञानं किञ्चिदेव उत्पद्यते न सम्पूर्णतया। अपि च गुरुभिः एवम् उक्तमासीत् अत्र केचन ग्रन्थाः अनेक
अनेकाभिः आवृत्तिभिः केचन ग्रन्थाः हस्तगताः भवन्ति, परन्तु गीताग्रन्थः अनेकाभिः आवृत्तिभिः इतोपि कष्टतरो भवति इति गुरुभिः उदीरितं वर्तते। तस्मात् कारणात् अत्र गीताग्रन्थविषये महान् प्रयत्नः अस्माभिः विधेयः वर्तते। न केवलं मासात्मकप्रवचनश्रवणेन, परन्तु गुरूणां सकाशे गत्वा अत्र श्रोत्रियं ब्रह्मनिष्ठम् इत्युक्तरीत्या समित्पाणिः श्रोत्रियं ब्रह्मनिष्ठमिति उपनिषत्सु उक्तरीत्या गुरूणां सकाशे गत्वा शरणागतिं कृत्वा अत्र सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज इत्यस्मिन् श्लोके अत्र शरणागतिः भगवता श्रीकृष्णेन उपदिष्टा वर्तते। सैव शरणागतिः अतीव मुख्यतमा वर्तते गीताध्ययनस्य विषये। तस्मात् तद्विद्धि प्रणिपातेन गुरूणां सविधे गत्वा शरणागतिं कृत्वा तत्र अनेकैः प्रश्नैः गुरून् सर्वानपि किञ्चित् क्लेशं प्रापय्य अनेकैः प्रश्नैः गुरून् क्लेशं प्रापय्य, नाम क्लेशं प्रापय्य इति हास्यार्थमुच्यते। अत्र क्लेशः नास्ति, परिप्रश्नेन सेवया इति, यतोहि तत्रैव श्लोके उक्तं वर्तते। परिप्रश्नेन सेवया, गुरुसेवया, गुरुशुश्रूषया विद्या इत्युक्तत्वात् गुरुसेवया परिप्रश्नपूर्वकं यथा भगवान् वाल्मीकिः गुरुं भगवन्तं नारदं यथा परिपप्रच्छ, एवमेव वयमपि सेवया, गुरुसेवया परिप्रश्नेन गुरूणां सकाशात् गीताज्ञानं वयं सम्पादयामः। तस्मात् कारणात् तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः। शरणागतिः आवश्यकी, गुरुसेवा आवश्यकी, परिप्रश्नः आवश्यकः। एतैः उपायैः अस्माकं गीताज्ञानम् उपलभ्यते। अपि च षड्दिनात्मके गुरूणां प्रवचने अभ्यासः अपि अत्यावश्यकः इत्युक्तः। अभ्यासः नाम कः? तत्र यतो यतो निस्सरति मनश्चञ्चलम् अस्थिरमिति तत्र अभ्यासस्य यः उपायः वर्तते सः उपायः तस्मिन् श्लोके कथितः वर्तते। अत्र गीताभ्यासविषये गीताग्रन्थं परित्यज्य इतरेषु लौकिकविषयेषु यत्र क्वापि मनः गच्छति चेत् तन्मनः समाकृष्य अत्र यतो यतो निस्सरति मनश्चञ्चलमस्थिरं तदस्थिरं मनः चञ्चलं मनः अचञ्चलं कृत्वा सुस्थिरं कृत्वा गुरूणाम् उपदेशे सुस्थिरं कृत्वा वयं गीताज्ञानं वयं प्राप्तुं शक्नुमः। तस्मात् कारणात् अभ्यासः अत्र अत्यावश्यकः इति गीताग्रन्थे प्रतिपादितो वर्तते। अपि च अनेके विषयाः गीताग्रन्थे वर्तन्ते। अत्र स्टीफन् हाकिङ्ग्स् महाशयेन यः सिद्धान्तः प्रतिपादितः, ऐन्स्टीन् महाशयेन यः सिद्धान्तः प्रतिपादितः, अपि च न्यूटन् महाशयेन यः सिद्धान्तः प्रतिपादितः, अत्र गामाविश्य च भूतानि धारयाम्यहमोजसा इत्युक्तत्वात् गुरुत्वाकर्षणशक्तिः तत्र गीतायां प्रतिपादिता वर्तते। अत्र पाश्चात्यैः अनेक वर्ष परिश्रमं कृत्वा पाश्चात्यपण्डितैः ये सिद्धान्ताः उपस्थापिताः वर्तन्ते ते सिद्धान्ताः हेलया नाम लीलया भगवता श्रीकृष्णेन गीताग्रन्थे कथिताः वर्तन्ते। तस्मादेव उच्यते कृष्णं वन्दे जगद्गुरुमिति। तस्मात् भगवतः अनुग्रहार्थम् अत्र भगवत् सान्निध्य संपादनाय नाम भगवत् तादात्म्य संपादनाय अत्र गीताग्रन्थः अध्येयः वर्तते। अत्र सन्तति सम्पद् रामायणतः पापविनाशः भारतकथया भक्तिविरक्ति भागवतेन जीवन्मुक्तिः गीताध्ययनात्। अत्र जीवन्मुक्तये गीताग्रन्थस्य अध्ययनं कर्तव्यं वर्तते।
तस्मादेव कारणात् श्रीकृष्णः अपि जीवन्मुक्तिलाभायैव अर्जुनं सम्मुखीकृत्य गीतां श्रीकृष्णः उपदिदेश। अत्र नायं हन्ति न हन्यते। अरे अर्जुन, शरीरे तव प्रेम वर्तते, अत्र शरीरम् अवश्यं नश्यति। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि इत्युक्तरीत्या शरीरम् अवश्यं नश्यति। अपि च विनश्यत् स्वविनश्यन्तं यः पश्यति स पश्यति। अत्र विनश्यत्सु शरीरेषु अविनश्यन्तम् आत्मानं यः पश्यति स एव पश्यति, स एव ज्ञानी इति भगवान् उपदिदेश। तस्मात् कारणात् जीवन्मुक्तये गीताग्रन्थः अध्येयः वर्तते। अपि च अत्र ऐकमत्यलाभाय परस्परं भावयन्तः इत्ययं श्लोकः अपि उक्तः। परस्परं भावयन्तः श्रेयः परम् अवाप्स्यथ। देवान् भावयत नाम देवानाम् अस्तित्वं हे मनुष्याः यूयं साधयत। देवाः अस्ति इति यूयं, देवाः सन्ति इति यूयं सर्वे भावयत। यदा यूयं सर्वे एवं रीत्या भावयत, देवाः अपि युष्मान् भावयन्ति। नाम यथा ते सम्यक् जीवनं यापितुमर्हन्ति तथा देवाः पश्यन्ति। देवाः अत्र मनुष्याणां कृते यदवश्यं वर्तते तदवश्यं देवाः दास्यन्ति। अत्र मनुष्यस्य ऊर्ध्वलोकस्य च सम्बन्धः वर्तते इति अयम् अंशः देवान् भावयतानेन इत्यस्मिन् श्लोके प्रतिपादितः वर्तते। तस्मात् कारणात् अत्र मनुष्यः मध्यमलोकपालः इति कालिदासः